श्रीमल्लारी स्तोत्र श्रीशङ्करावतारोऽयं खण्डराजो महामती तस्मै महालशेषाय मणिमल्लारये नमः। ऋषीणां यस्तपस्सिद्ध्या अवतीर्य महीतले दैत्याननाशयस्तस्मै मणिमल्लारये नमः। यो वेदमयामास्थाय महाश्वमपराजितं जङ्घे दैत्यरिपुं तस्मै मणिमल्लारये नमः। पीतवस्त्रपरिधाना पीताभरणभूषिता त्रैलोक्यवन्दितस्तस्मै मणिमल्लारये नमः। मार्गशीर्षे महामासे प्रत्यब्दं यन्महोत्सवः यो भीष्टदो विभुस्तस्मै मणिमल्लारये नमः। देवाः प्रतापमार्तण्ड भैरवाशत्रुकृन्तनः सर्वापत्तिहरस्तस्मै मणिमल्लारये नमः। खण्डराज प्रसीद त्वं सर्वापत्तिमपाकुरु पाहि मां त्वं प्रभो तुभ्यं मणिमल्लारये नमः। कायेन मनसा वाचा ये अपराधा मया कृतः तां क्षमस्व प्रभो तुभ्यं मणिमल्लारये नमः। खण्डराजस्तुतिमिमां त्रिसन्ध्यं यः पठेद्विजा सर्वान् कामान् स्वाप्त्वेह शिवलोके महीयते।